अथ ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः। ధన్యవాదములు. మన ఈ సనాతన హిందువు యూట్యూబ్ ఛానల్ రోజు ఒక భగవద్గీత శ్లోకం నేర్చుకుందాం అనే సిరీస్ ను మీరందరూ ఆదరించి సనాతన హిందువు ఛానల్ ను సబ్స్క్రైబ్ మరియు షేర్ చేస్తారని మనవి.